चक्षुरुन मिलितं येन तस्मै श्री आदि शिव समारंभा श्री शंकराचार्य मध्यमा श्री पुरुषोत्तम त्रिपाठ पर्यंता वंदे परंपरा। व्याकरण शास्त्रम अधिकृत्य मया किंचित उच्यते, इदं हि व्याकरण शास्त्रम लोकव्यवहारोपयोगी इति सर्वैः स्वीक्रियते। कथम लोकव्यवहारो हि अर्थबोधनाय शब्द प्रयोग द्वारैव लोकव्यवहारः प्रचलति। तत्र तत्तद् अर्थबोधनाय शब्दानां प्रयोग प्रसंगे शब्दः लोके प्रायः द्विविधः उच्यते, एकः साधु शब्दः एकश्च असाधु शब्दः। असाधु शब्दः तत्र समानायाम् अर्थावगतौ शब्देनापशब्देन शास्त्रेण धर्मनियमः क्रियते, साधु शब्दः एव प्रयोक्तव्यः, न साधु न असाधु शब्दः इति पतञ्जलिना महाभाष्ये प्रतिपादितम्। तेन साधु शब्देनैव अर्थबोधः कर्तव्यः, न अपशब्देन। तत्र शब्दसाधुत्वज्ञानार्थम् एव व्याकरणशास्त्रम् आरब्धं वर्तते। अत एव व्याकरणशास्त्रं शब्दानुशासनम् इति पदेनापि उच्यते। इदं च व्याकरणशास्त्रं पाणिनीयसूत्राष्टाध्यायी मूलरूपं व्याकरणशास्त्रस्य आधारभूता वर्तते। पाणिनीयसूत्राष्टाध्यायी तत्र उल्लिखितानां सूत्राणाम् अर्थबोधनाय अर्थविशेषे तद्घटकशब्दानां तात्पर्यग्रहणाय च परिभाषायाम् आवश्यकतानुभूयते। यथा दादाद्भदात् इत्यत्र स्वं रूपं शब्दस्या शब्दसंज्ञा इति शास्त्रेण गृहीतशक्त्या अर्थविशिष्टा दारूपा इत्याकारका अनुपूर्वी धातुसंज्ञिका भवति इत्यर्थः संजायते। एतादृशार्थस्वीकारे प्रणिदापयति इत्यादौ दाप् इत्यस्य भूसंज्ञा न स्यात् दात्वा भावात्। तत्र परिभाषा सर्वाः अपि परिभाषा सूत्रघटकपदानां अर्थविशेषे तात्पर्यग्राहकत्वेन अप्रामाण्यज्ञानानास्कन्दित शाब्दबोधजनकजनके जो है साहाय्यप्रदान प्रदानेन परिभाषाणां विधिशास्त्रोपकारकत्वम् एव सर्वैः अङ्गीक्रियते। अर्थात् विधिशास्त्रोपकारकत्वम् विधिशास्त्रघटकपदानां अर्थविशेषे तात्पर्यग्राहकत्वम् एव परिभाषात्वम् इति सर्वैः अङ्गीक्रियते। तत्र यद्यपि बह्व्यः परिभाषाः परिभाषेन्दुशेखरे नागेशभट्टेन वर्णिताः व्याख्याताश्च सन्ति, तासु परिभाषासु अन्यतमा एका परिभाषा वर्तते जदागमाः।